पराशरात्मजं वंदे सुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय नमोवाच युधिष्ठिरस्यान्तनवं पुनरेव श्रुत्वा धर्माण शेषेण पावनानि च सर्वशः युधिष्ठिरस्यान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं जाप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभम् ओ धर्मः सर्वधर्माणां भवतः परमो मदः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुन्नेव देवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्यतः तमेव चात्ययम् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यम् च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखादिगो भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् लोकनादं महद्भूतं सर्वभूत भवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चे नरः सदा परमं यो महत्तेज परमं यो महत्तपः अपरमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवत्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि इत्यादानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः चन्दो नुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतां शुद्धो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य स्यान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूप दैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्य सहस्रनामस्तोत्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धवो भानुरिति बीजम् देवकी नन्दन स्रष्टेति शक्तिः उद्भवक्षोपणो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् रदाङ्गपाणिरक्षोभ्य इति नेत्रम् आनन्दं परब्रह्मेति योनिः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यक्ति सहस्रनामजपे विनियोगः ध्यानम् क्षीरोदङ्गप्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां माला क्लुप्तासनस्तः स्फटिकमणिनिभैः मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीया दरिनलिनगदा शङ्खपाणिर्मुकुन्दः
उपादौ यस्य नाभिर्यसुर चन्द्रश्च सूर्यौ च नेत्रे कर्णावासा शिरोद्यैर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगभोविद्गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिमृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सान्तं कौस्तुभोत्पादितम् पुण्योपेतं पुण्डरीकाय ताक्षं विष्णुं वन्दे सर्वलोकैकनाथं समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सचङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलसोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य भीमसिंहासनो आसीनमम्बुतश्यामम् आयताक्षमलङ्कृतम् चन्द्रामनम् चतुर्बाहुम् श्रीवत्साञ्चितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः ओमात्मा परमात्मा च मुक्तानां परमान्वितिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरयेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानुर्भूत सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भो शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनस्त्वस्तविष्ठस्तविरोध्रुवः प्रभूतस्त्रिककुब्ध मा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणोप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशशरणं शर्मा विश्ववेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः पुरुषाकपिरमेयात्मा सर्वयोग विनिःसृतः वसुर्वसुमना सत्या समात्मा संहितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिस्रवाः अमृतस्याश्वतस्थानुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वच्छेनो जनार्दनः वेदो वेद विदव्यङ्गो वेदाङ्गो वेद विद्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्योः चतुर्द्रंष्ट्रा चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जरिजादिजा अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनट्रांशुः अमोघकृतिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो द्रुतात्मा नियमोऽयमः तेजो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महादिदृक् महेशासो मही भक्ता श्रीनिवासकृताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिद्गमनो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृद्धः सर्वदृक्सिंहः सन्धाता सन्धिः
अजो धुर्मशनस्यास्ता विश्रुतात्मा सुरारिहा निमिषो निमिषस्रग्वी वाचस्पति रुदारदेः अग्रणी कामनी श्रीमान् न्यायोदिता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निरुक्तात्मा समृद्ध संप्रमर्थनः अह संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक्विद्विषौकुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टतुष्टिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः उषाही वृषभो विश्वकर्त्वा वृषोदरः वर्धनो वर्धमानक्ष विविक्तः श्रुतिसागरः सुभुजो दुर्धरो पत्नी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः सिपि विष्णुः प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतां शुद्धवो भानुश्च शिबिन्दुस्तुलेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भोजभव्यभवन्नाद भवनपावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावक्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेश्च शिखण्डीनः सोऽवृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रदिद प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्ददरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरश्चौरिजनेश्वरः अनुकूलस्य तावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृतो महर्ति वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलक्षरभो भीमस्तमयज्ञो हरिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः वीक्षरोहितो मार्गो हेतुर्दामोदरो महीधरो महाभागो वेगवानमितासनः उद्धवक्षोभणो देव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदोर्ध्रुवः परार्थिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्रणवपृदुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरजोत्यजः ऋतुसुदर्शनकारः अवग्रः संवक्षरो दक्षो विश्रामो विश्व